ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः षड्विंशोऽध्यायः। श्रीभगवानुवाच अथ ते सम्प्रवृच्छामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः। ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णयेतत्ते हृदयग्रन्थिभेदनम्। अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिर्विश्वं येन समन्वितं स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यद्रक्षयैवोपगताम् अभ्यपद्यत लीलया। गुणैर्विचित्रः सृजतीं स्वरूपः प्रकृतिं प्रजः विलोक्य मुमुहे सद्यः स इह ज्ञानगुहया एवं पराभिध्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं भवत्यकर्तुरीशस्य साक्षिणो निर्वृतात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम्। देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम ब्रूहि कारणयोरस्य सदसच्च यदात्मकम्। श्रीभगवानुवाच यत्तत्त्रिगुणमव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुरविशेषं विशेषवत् पंचभिः पंचभिर्ब्रह्म चतुर्भिर्दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः। महाभूतानि पञ्चैव भूरापोऽग्निर्मरुन्नवः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे। इन्द्रियाणि दश श्रोत्रं त्वग्द्रगसनसानासिकः वाक्करौ चरणौ मेढ्रं पायुर्दशम उच्यते मनोबुद्धिरहङ्कारश्चित्तम् इत्यन्तरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षणरूपया। एतावानेव संख्यातो ब्राह्मणः सगुणस्य सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः प्रभावं पौरुषं प्राहुः कालमेके यतो भयम् अहङ्कारविमूढस्य कर्तुः प्रकृतिमीयुषः प्रकृतिर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टायतः स भगवान् काल इत्युपलक्षितः अन्तः पुरुषरूपेण कालरूपेण यो बहिः समन्वेत्तेष सत्त्वानां भगवानात्ममायया। देवाच्छुभितधर्मिण्यां स्वस्यां योनौ परः पुमान् आधत्तवीर्यं शाश्वत महतत्त्वं हिरण्मयं विश्वम् आत्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसा पिबत्तीव्रम् आत्मप्रश्वापनं तमः यत्तत्सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकं स्वच्छत्वमविकारित्वं शान्तत्वम् इति चेतसः
वृत्तिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परः महतत्त्वाद्विकुर्वाणाद् भगवद्वीर्यसम्भवात् क्रियाशक्तिरहङ्कारस्त्रिविधः समपद्यत वैकारिकस्तैजसश्च तामसश्च यतो भवः मनसश्चेन्द्रियाणां च भूतानां महतामपि सहस्रशीर्षं साक्षाद् अध्यमनन्तं प्रचक्षते संकर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरविमूढत्वम् इति वा स्याद् अहङ्कृते वैकारिकाद्विकुर्वाणान् मनस्तत्त्वमजायत यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः यद्विदुर्यन्निरुद्धाख्यं ऋषिकाणामधीश्वरं शारदेन्दीवरश्यामं संराध्यं योगिभिः शनैः तैजसात्तु विकुर्वाणाद् बुद्धितत्त्वमभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणामनुग्रह संशयोऽथ विपर्यासो निश्चयः स्मृतिरेव च स्वाप इत्युच्यते बुद्धिर्लक्षणं वृत्तितः पृथक् तैजसानीन्द्रियाण्येव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिर्बुद्धिर्विज्ञानशक्तिता तामसाच्च विकुर्वाणाद् भगवद्वीर्यनोदितात् शब्दमात्रमभूत्तस्मान् नवः सूत्रं तु शब्दगम् अर्थाश्रयत्वं शब्दस्य दृष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नवसो लक्षणं कवयो विदुः भूतानां छिद्रदात्रत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मधिष्ण्यत्वं नवशो वृत्तिलक्षणं नवशः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शो भवत्ततो वायुस्त्वक् स्पर्शस्य च संग्रह मृदुत्वं कठिनत्वं च शैल्यमुष्णत्वमेव च एतस्पर्शस्य सस्पर्त्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहनं प्राप्तिर्नेत्रत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणाम् आत्मत्वं वायुः कर्माभिलक्षणं वायोश्च स्पर्शतन्मात्राद् रूपं दैवेरितादभूत् समुत्थितं ततस्तेजश्चक्षुरूपोपलम्भनं द्रव्याकृतत्वं गुणता व्यक्तिसंस्थात्वमेव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः द्यौतनं पचनं पानम् अदनं हिममर्दनं तेजसो वृत्तयत्वेताः शोषणं क्षुत्रणेव च रूपमात्राद्विकुर्वाणात् तेजसो दैवनोदितात् रसमात्रमभूत्तस्माद् अम्भो जिह्वारसग्रह कषायो मधुरक्तिस्ता कट्वम्ल इति नैकधा भौतिकानां विकारेण रस एको विविद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयत्विमः रसमात्राद्विकुर्वाणाद् अम्भसो दैवनोदितात् गन्धमात्रमभूत्तस्मात् पृथ्वीघ्राणस्तु गन्धगः करम्भपूतिसौरभ्य शान्तोग्राम्लादिभिः पृथक्
द्रव्यावयवैषम्यात् गन्ध एको विविध्यते भावनं ब्रह्मणः स्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथ्वीवृत्तिलक्षणम् नभो गुणविशेषोऽर्थो यस्य तच्छ्रोत्रमुच्यते वायुर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्छक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद्रशनं विदुः भूमिर्गुणविशेषोऽर्थो यस्य सघ्राण उच्यते परस्य दृश्यते धर्मो यपरस्मिन् समन्वयात् अतो विशेषो भावानां भूमावेवोपलक्ष्यते एतान्यसंहत्य यदा महदादीन् सप्त वै कालकर्मगुणोपेतो जगदादिरूपाविशत् ततस्तेनानुविद्धेभ्यो युक्तेभ्योऽण्डमचेतनम् उत्थितं पुरुषो यस्माद् उदतिष्ठदशौ विराट् एतदण्डं विशेषाख्यं क्रमवृद्धैर्दशोत्तरैः तोयादिभिः परिवृतं प्रधानेनाव्रतैर्वहि यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मयादण्डकोशात् उत्थाय सलिलेशयात् तमाविश्य महादेवो बहुधा निर्विभेदकं निरभिद्यतास्य प्रथमं मुखं वाणी ततोऽभवत् वाण्यावह्निरथो नाशे प्राणोतो घ्राण एतयोः घ्राणाद्वायुरभिध्येताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभिध्येताम् कर्णौ श्रोत्रं ततो दिशः निर्विभेदविराजत्वं ग्रामस्म स्वादयस्ततः तत औषधयश्चासन् शिष्णं निर्विभेदे ततः रेतस्तस्मादाप आसन् निरविद्यत वै गुदम् गुदादपानोपानाच्च मृत्युर्लोकभयङ्करः हस्तौ च निरविद्येतां बलं ताभ्यां ततः स्वराट् पादौ च निरविद्येतां गतिस्ताभ्यां ततो हरिः नाड्योश्च निरविद्यन्त ताभ्यो लोहितमाभृतं नद्यस्ततः समभवन् उदरं निरविद्यत क्षुत्पिपाशे ततः स्यातां समुद्रस्त्वेतयोरभूत् अथास्य हृदयं भिन्नं हृदयान्मन उत्थितम् मनसश्चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पतिः अहङ्कारस्ततो रुद्रश्चित्तं चैत्यस्ततो भवत् एते यभ्युत्थिता देवा नैवास्योत्थापने शकन् पुनराविविशुः खानि तमुत्थापयितुं क्रमात् वह्निर्वाचा मुखं भेजे नोदत्तिष्ठत्तदा विराट् घ्राणेन नासिके वायुर्नोदत्तिष्ठत्तदा विराट् अक्षिणी चक्षुषादित्यो नोदत्तिष्ठत्तदा विराट् श्रोत्रेण कर्णौ च दिशो नोदत्तिष्ठत्तदा विराट् त्वचं रोमभिरोखध्यो नोदत्तिष्ठत्तदा विराट् रेतसाशिस्नमापस्तु नोदत्तिष्ठत्तदा विराट् गुदं मृत्युरपानेन नोदत्तिष्ठत्तदा विराट् हस्ताविन्द्रोवलेनैव नोदत्तिष्ठत्तदा विराट्
विष्णुर्गत्येव चरणौ नोदत्तिष्ठत्तदा विराट् नाडीर्नद्यो लोहितेन नोदत्तिष्ठत्तदा विराट् क्षुत्रद्भ्याम् उदरं सिन्धुर्नोदत्तिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदत्तिष्ठत्तदा विराट् बुद्ध्या ब्रह्मणी हृदयं नोदत्तिष्ठत्तदा विराट् रुद्रोऽभिमत्या हृदयं नोदत्तिष्ठत्तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद्यदा विराट् तदैव पुरुषः सलिलादुदतिष्ठत यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोधियः प्रभवन्ति विना येन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत्। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयेस्तत्त्वसमाम्नाये षड्विंशोत्सवः श्रीकृष्णार्पणमस्तु। ओं नमो भगवते वासुदेवाय। श्रीकृष्णः शरणं मम। श्रीपरमात्मने नमः।